गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञानं विदुशेखरभारतीम्। मूकपञ्चशती स्तुतिशतकम्। शुद्धां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणां पुस्तकधारिणीम् अभयदां जाढ्यान्धकारापहम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। पाण्डित्यं परमेश्वरी स्तुतिविधौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि गुम्भनानि विगलद् गर्वाणि शर्वाणि ते स्तोतुं त्वां परिपुल्लनीलनलिना श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः। तापिञ्चस्तबकत्विषेतनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमोमुषे पुररिपोर्वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्तै परञ्ज्योतिषे। ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्धूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भसतां काञ्चीपुरे माममी पायासुः परमेश्वरप्रणयनी पादोद्भवाः पांसवः। कामाडम्बरपूरया शशिरुचा कम्रस्मितानान्त्विषा कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते। कामाक्षीणपराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शान्तरा वामाक्षी जनमौलिभूषणमणिर्वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे। श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनामानने सीमाशून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम्। प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं
मिश्रं समुद्भावयन् काळिन्दीलहरीदशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषमै स्थारुण्यलीलागृहै स्तारानाथकिशोरलाञ्छितकचै स्ताम्रारविन्देक्षणैः मातः सत्क्रियतां मनो मनसि च प्रागल्भ्यनाडिन्धमैः कम्पातीरचरैर्घनस्तनभरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजसञ्चयपाटवेन किरणाम् उष्णद्युतेर्मुष्णति काञ्चीमध्यगता दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तः केशरुचाञ्चयैर्भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयेर्नेत्रद्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित् कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाशवैग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सता मेका पुण्यपरम्परा पशुपते राकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्यापरन्देहिनां लोकानां क्षणमात्रसंस्मरणत सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीं निकापितटिनी कारुण्यपाथोमयी ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भावके रेखायत्कचसीं निशेखरदशां नैशाकरीकाहते औन्नत्यं मुहुरेति येन समहान् मेनासखः सासुमा कम्पातीरविहारिणा सशरणास्तेनैव धाम्ना वयम् अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोर्बाह्वोश्च मूलं स्पृशा नुत्तं सेन मुखेन च प्रतिदिनं दृह्यन् पयोजन्मने माधुर्येण गिराङ्गतेन मृदुना हंसाङ्गनां ह्रेपयन् काञ्चीसीं निचकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं काळायश्छवितस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्योष्मनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके तन्वानं निजकेळिसौधसरणिं नैसर्गिकीणाङ्गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम्
अंहो वञ्चनचञ्चु किञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छ विपाकशासनमणेः पौष्पेशवं पौरुषम् अलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवनी वैराकरप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्याञ्चिता काञ्चीसीमनिकामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्बभवत्कटाक्षरजनी मन्देऽपि मन्दस्मिता ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनम् द्राक्षामाक्षिकमाधुरीमदभर व्रीडाकरी वैखरी कामाक्षी स्वयमातनोत्यभिसृतिं वामे क्षणेव क्षणात् काळिन्दी जलकान्तयस्मितरुचि स्वर्वाहिनी पाथसी प्रौढध्वान्तरुचस्फुटाधरमहो लौहेत्यसन्ध्योदये माणिक्योपलकुण्डलांशुशिखिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमा कामाक्षिराजन्ति ते कळकळरणत्काञ्ची काञ्ची विभूषणमालिका कचभरलसच्चन्द्रा चन्द्रावतंससधर्मणि कविकुलगिरश्रावं श्रावं मिळत्पुळकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची वीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनोभवजित्वरी जननि मनसो योग्यं भोग्यं नृणान्तव जायते कथमिव विना काञ्ची भूषे कटाक्षतरङ्गितम् भ्रमरितसरित्कूलेन् नीलोत्पलप्रभया भया नतजनतमखण्डी तुण्डीरसीं निविजृम्भते अचलतपसामेकः पाकः प्रसूनशरासना प्रतिभटमनोहरी नारी कुलैकशिखामणिः मधुरवचसो मन्दस्मेरामतङ्गजगामिना स्तरुणिमजुषस्तापिञ्छाभास्तमः परिपन्थिनः कुचभरनताः कुर्यर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्ची भाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिस्तां पिञ्छश्रीप्रपञ्चन चुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्ची लीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूया सुर्मे कुरङ्गविलोचनाः कुसुमविशिखाराते रक्ष्णां कुतूहलविभ्रमाः।